Shri Gurubhyo Namaha. Shubhodaya and good morning. This is Nitin Sridhar, Chief Curator of Indica Moksha, and I welcome you all to the inaugural session of Third Global Festival of Oneness. Let me begin with a small prayer. Om Sada Shiva Samarambham Shankaracharya Madhyamam Asmadacharya Paryantam Vande Guru-Parampara Ishvaro Gururatmeti Murti Bheda Vibhagine Vyomavad Vyapta Dehaya Shri Dakshina Murtaye Namaha Shruti Smriti Purananam Alayam Karunalayam Namami Bhagavadpadam Shankaram Loka Shankaram Shri Gurubhyo Namaha Hari Om. Today is a very auspicious day to all of us who hold Shankaracharya Bhagavadpada in high esteem. We have all gathered here to celebrate the birth anniversary of Jagadguru Adi Shankaracharya Bhagavadpada, who is one of the foremost thinkers, socio-cultural, spiritual architects in the history of mankind. And for the last 2 years, Indica Moksha, Advaita Academy, has been hosting this Global Festival of Oneness on the occasion of Shankara Jayanti as a 1-month-long online celebration of his life, works, and legacy. And this initiative was actually conceived as our tribute in a very humble, in a very small manner, our tribute and a show of reverence towards the entire Guru-Parampara that starts with Bhagavan Sadashiva, has Veda, Vyasa and Shankaracharya at middle, and is still continuing till today with our own Acharyas. This year, this year also, like the last 2 years, we are celebrating it as a 1-month-long online festival. It starts today and it will go on till June 5th. And we will be having 2 sessions every day. Morning session starts at 7 and evening session starts at 7 p.m. And we will be featuring more than 50 scholars, sages, and seekers who all have agreed to come to share about Shankara's life, Shankara's works, Shankara's philosophy, and multiple dimensions of Shankara's contributions, including philosophy, oneness, leadership, and more. I request everyone to join in this 1-month-long period of celebration, learning, and reflection. With this very brief opening remarks, I now let us begin today's session with Vedic chanting by my colleague Sri Bhima Shankar, who is coordinator at Indica Moksha and Indica Yoga. Bhima, request you to start with Vedic chanting. Om Shri Gurubhyo Namaha Harihi Om Om Ganana Antva Ganapatigum Havamahe Kavim Kavinamupamashravastamam Jeshtarajam Brahmanam Brahmanaspata Anashunvannodibhisi Dasadanam Om Mahagणपतये नमः Om Prano Devi Saraswati Vajeebharvajineevati Dheenama Vitriyavato Ano Divo Brahatah Parvatada Saraswati Yajatagantu Yagnam Om Vagdevjai Namaha Om Sahana Vavatu Sahanau Bhunaktu Sahaviryankaravavahai Tejasvinavadhitamastu ma vidvishavahai Om Shanti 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 Om Bhagurvaivarunihi Varunam Pitaram Vasasara Adhihi Bhagavo Brahmeti Tasma Etat Provacha
अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तदुम्होवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वर्णं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुम्होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वर्णं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुम्होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा मनो ब्रह्मेति व्यजानात् मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ते मनः प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वर्णं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुम्होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा विज्ञानं ब्रह्मेति व्यजानात् विज्ञानाद्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ते विज्ञानं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वर्णं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुम्होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा आनन्दो ब्रह्मेति व्यजानात् आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्यभिसंविशन्तीति सैषा भार्गवी वारुणी विद्या परमे व्योमन् प्रतिष्ठिता य एवं वेद प्रतिष्ठति भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नन्ननिञ्जात तद्व्रतं प्राणो वा अन्नं शरीरमन्नादं प्राणे शरीरं प्रतिष्ठितं शरीरे प्राणः प्रतिष्ठितः तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठते अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नन्न परिचक्षेत तद्व्रतम् आपो वा अन्नं ज्योतिरन्नादम् अप्सु ज्योतिः प्रतिष्ठितं ज्योतिष्यापः प्रतिष्ठिताः तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठते अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं बहुकुर्वीत तद्व्रतं पृथिवी वा अन्नम् आकाशोऽन्नादः पृथिव्यामाकाशः प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठते अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या न कञ्चन वसतौ प्रत्याचक्षेत तद्व्रतं तस्माद्यया च विधया वह्वन्नं प्राप्नुयात् अराध्यस्मा अन्नमित्याचक्षते
एतद्वै मुखतो अन्नगुं राद्धं मुखतोऽस्मा अन्नगुं राध्यते एतद्वै मध्यतो अन्नगुं राद्धं मध्यतोऽस्मा अन्नगुं राध्यते एतद्वा अन्ततो अन्नगुं राद्धं अन्ततोऽस्मा अन्नगुं राध्यते य एवं वेद क्षेम इति वाचि योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायौ इति मानुषीः समाज्ञाः अथ दैवीः तृप्तिरिति वृष्टौ बलमिति विद्युति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीत प्रतिष्ठावान् भवति तन्मह इत्युपासीत महान् भवति तन्मन इत्युपासीत मानवान् भवति तन्नम इत्युपासीत नम्यन्ते एस्मै कामाः तद्ब्रह्मेत्युपासीत ब्रह्मवान् भवति तद्ब्रह्मणः परिमर इत्युपासीत पर्येण म्रियन्ते द्विषन्तः सपत्नाः पर्ये प्रिया भ्रातृव्याः स यश्चायं पुरुषे यश्चासावादित्ये स एकः स य एवंवित् अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रम्य एतं प्राणमयमात्मानमुपसङ्क्रम्य एतं मनोमयमात्मानमुपसङ्क्रम्य एतं विज्ञानमयमात्मानमुपसङ्क्रम्य एतमानन्दमयमात्मानमुपसङ्क्रम्य इमान् लोकान् कामान्यीकामरूप्यनुसञ्चरन् एतत्सामगायन्नास्ते बुहा बुहा बु अहमन्नमहमन्नमहमन्नम् अहमन्नादो अहमन्नादो अहमन्नादः अहग्गश्लोककृदहग्गश्लोककृदहग्गश्लोककृत अहमस्मि प्रथमजावृतास्य पूर्वं देवेभ्यो अमृतस्य नाभायि यो मा ददाति स देवमावाह अहमन्नमन्नमदन्तमाग्नि अहं विश्वं भुवनमभ्यभवां सुबन्नज्योतिः य एवं वेद इत्युपनिषत् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 हरिः ॐ तत्सत्। Thank you, Bhima Shankar, for the wonderful beginning, for providing wonderful beginning to this session, to this celebration through Vedic chanting. On this auspicious occasion, we are very blessed to have with us Acharya Mahamahopadhyaya Brahma Shri Avadhani Chiravuri Sri Rama Sharma Ji as the chief guest of this inaugural session. Thank you, Acharya, for agreeing to deliver this inaugural address on Shankara Vangmayam. Here is a brief introduction to Acharya. Acharya Mahamahopadhyaya Brahma Shri Avadhani Chiravuri Sri Rama Sharma Ji is an erudite Vedic scholar, multilinguist, prolific author, and distinguished academician. He has performed more than 100 Ubhayabhasha Ashtavadhanams in both Telugu and Sanskrit across the country. An exceptional orator, Dr. Sharma's discourses and Purana Pravachanams are most sought after by devotees and spiritual seekers in both the Telugu states. Dr. Sharma's expertise lies in various subjects including Purva Mimamsa, Vyakarana, Krishna Yajurveda, Telugu and Sanskrit literature, Veda, Vedanta, Shastras, Martha, to name a few.
He has served as an examiner of Vedas, Shastra and Smartas at the Sri Godavari Mandala Veda Shastra Pravardhaka Sabha in Amalapuram since 1990. He has served as an NSS program officer for the unit of Sri Gautami Vidyapeetham, and he has delivered lectures as a visiting professor at the Sanskrit department at University of Pune and Rashtriya Sanskrit Vidyapeetham at Tirupati. An exceptional, as an exceptional author, Dr. Sharma's Sanskrit works include Shastra Deepika Bhatta Deepikayo Taulya Vicharaha, a book written on Purva Mimamsa for his PhD, published in 1998. Another important work is Shrauta Lexicon work, book on Shrauta Paribhashika Padakosha, published by University of Pune in 2001. And another important work is Yajnapatra Parichaya, a script prepared in Sanskrit and Telugu, published by Rashtriya Samskrita Vidyapeetham, deemed university, Tirupati in 2007. And Acharya has been conferred with many awards and titles, including Mimamsa Bhaskara, Veda Bhashya Vibhushana, Srimad Bhagavata Saptaha Pravachana Chakravarti, and many more. We are very delighted and we are very blessed to have you here, Acharya, on this sacred occasion. I request you to please deliver your inaugural address and bless us more. Shri Gurubhyo Namaha. Adi Shankaracharya Samasu Sarvathanam Krame Unutva Kutucha Sustamam Vidatam. Ryan Patmukham System Sikkandi Datputra Parasarancha Vyasam Sukam Bhodapadam Mahantam Govinda Yogindra Sustam Shankaracharya Mathas Bhagavapadanta Prasthanavadanta Sustam Tantrapadam Bharatigadharanya Sattadam Anatosam Shankaracharya Keshavam Padarayanam Sutra Bhashya Bhutto Vande Bhagavanto Sabhaye Namaha. Guru Bhashalo Japamanara, Sanskritanlo Japamanara. Hello. Yes, Samskrita. Samskrite Vaktavyam. Yeah. Samskrite Vaktavya. Gurubhyo Namaha. Adya Shankara Jayanti iti uchyate. Jayanti शब्दस्य ये दिवंगताः तेषां जन्मदिवसः जयन्ती शब्देन उच्यते इति। दिवंगताः इति चेत् अवतारपुरुषाणां दिवङ्गमनम् इति विशेषतया न वक्तव्यम्। अवतारसमाप्तिः इति तस्य वर्धन्ति इत्यादि रूपेण लोके व्यवहारो भवतु। अद्य शंकराचार्याणाम् उत्पत्तिदिवसः इति। अवतारः यस्मिन् दिवसे जातः सः अयं दिवसः प्रतिसंवत्सरं क्रियते अस्माभिः। शंकरः 32 वत्सरेषु यानि कार्याणि अकरोत् तादृशं सामान्यः कोऽपि जनः कर्तुं न शक्नुयात्। अतः एव शंकर विजय नामके ग्रंथे श्री विद्यारण्य श्री चरणैः साक्षात् परमेश्वर एव देवानां प्रार्थनया भूलोके अवतीर्णः इति सुस्पष्टं। यथा रामकृष्णाद्यवतारेषु देवतानां प्रार्थनया रामरूपेण कृष्णरूपेण विष्णुः अवततार, तद्वत् साक्षात् शंकरः कैलासवासी उमापतिः भूलोके अवततार शंकराचार्य रूपेण इति। तेषाम् आधुनिक दृष्ट्या तेषां जन्म कदा भूतु, पिता कः, माता का इत्यादि विचाराः प्रवर्तन्ते, परन्तु संप्रदाये तेषां विचारापेक्षया
तादृश विचारापेक्षया केवलं तदुक्तीः परिशील्य कियत् ज्ञानं लोकाय उपदिदेश इत्येतद्विषये महान्तं विचारं प्रवर्तयन्ति प्राचीनानां सम्प्रदाये प्राचीनाः भवतु। इदानीम् अस्माभिः शङ्करवाङ्मयम् इति अधिकृत्य अत्र वक्तव्यमिति चिन्तितं। तदनुसारेण मद्बुद्ध्यनुसारेण यत्किञ्चित् शङ्कराचार्याणां विषये वक्तुमीहे। अस्तु, इदानीं लोके जगद्गुरुः इति शब्देन बहवो व्यवह्रियन्ते, परन्तु शङ्कराचार्याणां जगद्गुरुत्वं सुप्रसिद्धं। यतः ततः पूर्वं बहुषु mateषु तत्तन्मतेषु लग्नाः ये वर्तन्ते तेषां मते साक्षात् मोक्षरूपः पुरुषार्थः न सिद्ध्यति। केवलं वेदांत अर्थात उपनिषद विज्ञानेनैव तमेतमौपनिषदं पुरुषं विद्धि तमौपनिषदं पुरुषं पृच्छामि इत्यादि शुद्धवचनैः उपनिषत् प्रतिपादितस्य विषयस्यैव मोक्षस्वरूपत्वम्, अन्यथा मोक्षः न सिद्ध्यति इति प्रतिपादितम्। अनन्तरं धर्म अर्थ काम मोक्षाः इति पुरुषार्थाः चत्वारः दृश्यन्ते लोके। वस्तुतः धर्म विज्ञानेन धर्म आचरणेन अर्थकामो सिद्ध्यते इति, धर्मानुकूल अर्थकाम फलं यदा सिद्ध्यति तत् अनुभवाय भवति। अधर्मरूपेण संपादितः अर्थः कामो वा स तु श्रेयसे न कल्पते इति तेषां सिद्धान्तः। अनन्तरं धर्माचरणेन चित्तशुद्धिः उत्पद्यते। यदा चित्तशुद्धिर्भवति तदैव ज्ञानं प्रविशति मनसि। तादृश आत्मज्ञानेन सः मोक्षं लभते इति वस्तुतः अद्वैत सिद्धान्तः एतादृशो वर्तते। मोक्षो नाम केवलं चत्वारः मोक्षाः शास्त्रेषु प्रतिपादिताः: सालोक्य, सारूप्य, सामीप्य, सायुज्य रूपेण चतुर्विधाः इति। तत्र सालोक्यं नाम वैकुंठादि लोकप्राप्तिः, कैलासादि लोकप्राप्तिः, तस्मिन् लोके निवसति अयं कैश्चित् पुण्यैः पुण्यविशेषैः। एवं सारूप्यम् इति चेत् पश्यामः लोके विष्णु देवालयेषु द्वारपालकरूपेण वर्तमानाः तेपि चतुर्भुजाः गदाधारिणः इत्यादि रूपेण वर्तन्ते। तेन किं भवति? ईश्वरेण सह समानरूपत्वं लभते इति। सोऽपि कश्चन मोक्षविशेष एव। अनन्तरं सामीप्यस्थितिः, साक्षात् परमेश्वरस्य समीपे वर्तमानाः गरुडः, विश्वक्सेनः, आहोसुत नन्दी, भृङ्गी इत्यादयः ते सर्वेपि सामीप्यमोक्षं प्राप्तवन्तः। परन्तु सायुज्यम् इत्यस्य बहुभिः अन्ततो गत्वा विद्यारण्यश्रीचरणैः शङ्करभगवत्पादैः सर्वैः लिखितं यद्वर्तते तल्लीनता, परमेश्वरे लीनत्वम्, अर्थात् परमेश्वरे मिश्रीभूय वर्तते इति। मिश्रीभूय इति चेत् द्वौ पदार्थौ वर्तेते इति ज्ञायते, तदपि नास्ति। यथा रन्ध्रसहितः घटः वर्तते, लोके पश्यामः तत्र मार्गेषु किञ्चित् भक्ष्यं निर्माय ददाति, तत्र रन्ध्रसहितेषु रन्ध्रसहिते घटे अग्निं प्रक्षिप्य अधस्तात् वर्तमानपदार्थस्य उष्णता सम्पादनाय क्रियते। तादृशं घटं यदि जले प्रक्षिपामः अथवा जले निमज्जयामः तर्हि घटेपि जलं वर्तते, अन्ततः प्रवाहरूपेण वर्तमानं जलमपि वर्तते। नद्यां यदि निमज्जयामः तर्हि
जलम आत्मा इति विभावयामः अस्मिन् उदाहरणे। एतद् घटमध्येपि जलं वर्तते, छिद्रसहिते घटे बहिरपि जलं वर्तते। यदा अयं घटः नश्यति, भग्नो भवति, तस्मिन् समये घटवर्ति जलमपि तस्मिन् जले लीयते। महानद्यां वर्तमान जले छिद्रघटान्तर्वर्ति जलमपि लीयते। तत् पुनः विवेक्तुं न शक्यते। वस्तुतः विचार्यमाणे छिद्रघटान्तर्वर्ति जलं बहिष्ठं नदीजलम् एकरूपेण एव वर्तते वा, छिद्रघटत्वात् अहोसद् भिन्नरूपेण वर्तते वा? भिन्नरूपं नास्ति, तेनैव मिलित्वा वर्तते। परन्तु घटमिति एक परिधिः वर्तते। यदा अयं घटः आम्रः अर्थात् न पक्वः, तर्हि किञ्चित् रूपेण तत्रैव मृदुरूपेण लीयते। अनन्तरं तत्र वर्तमानं जलमपि तस्मिन् लीयते। एवं सर्वव्यापी परमात्मा, यतोहि विष्णुः इति शब्दस्य वेदभाष्यादौ केवलं सर्वान्तर्यामी सर्वव्यापी इत्येव अर्थः प्रतिपाद्यते। निघण्टुषु चतुर्भुजः शङ्खचक्रगदायुधः इत्यादि रूपेण यद्यपि विशेषरूपेण सगुणरूपेण प्रतिपाद्यते, परन्तु वेदे वर्तमान विष्णुशब्दः यज्ञो वै विष्णुः इति वर्तते। यज्ञस्य व्यापित्वं यद् वर्तते तेन विष्णुत्वम्। एवं परमात्मा सर्वव्यापी। अत एव तत्र उपनिषत्सु लक्षणानि प्रतिपादितानि। यतो वा इदानीम् अत्र उपनिषत्तया यद् पारायणरूपेण पठितं वर्तते, पठिता वर्तते, तत्रापि एकं लक्षणं प्रतिपादितं। किमिति तत्? यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्रयं चपि संविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति इत्येवं लक्षणं प्रतिपादितं। यस्मात् सर्वोऽपि प्रपञ्चः, न केवलं भूतानि जङ्गमानि स्थावराणि इत्येतत् नास्ति, सर्वोऽपि प्रपञ्चः यस्मात् परमात्मनः सकाशात् प्रादुर्भूतः। यतो वा इमानि भूतानि जायन्ते, तर्हि आकाशादिः प्राणी न भवति किल इति कैश्चित् उच्येत। परन्तु तदधिष्ठान देवतारूपेण सर्वत्र वर्तते इत्येव अद्वैतसिद्धान्तः। तदेव अनुसृत्य पूर्वमीमांसायामपि यदा होमः कार्यः, तस्मिन् समये यां देवताम् उद्दिश्य यागो वा होमो वा भवति, तान् देवतान् ध्यायेत् इति प्रतिपाद्यते। तर्हि आकाशविषये भुवः इत्यनेन अन्तरिक्षं प्रतिपाद्यते। अंतरिक्षाय स्वाहा इति साक्षात् वचनान्यपि वर्तन्ते। तर्हि तस्यापि अधिष्ठानदेवता स्वरूपं वर्तते इति। अत एव मीमांसायां कुमारभट्ट अपि वेदपुरुषाणां स्वरूपं प्रतिपाद्य वेदपुरुषस्य अभिप्रायः अस्माभिः ज्ञातव्यः इति विचारयन्ति। अस्तु, इदानीं किं जातं? तस्माद्वा एतस्माद् आकाशः सम्भूतः इत्यादि श्रुतिवचनानि यदा वयं स्वीकुर्मः, विचारयामः, तदा तस्मात् आत्मन एव सर्वव्यापी चैतन्यरूपः यद् आत्मा, यः आत्मा वर्तते, तस्मादेव एतत् सर्वं प्रादुर्भूतम् इति उपनिषद्वाक्यानि विचार्य परमात्मनः स्वरूपम् एतत् इति सर्वव्यापित्वं, चैतन्यं, चेतनत्वम् इत्यादि रूपेण तस्य स्वरूपं निर्धारयामासुः शंकर भगवत्पादः। अन्येषां मतेषु सगुणस्वरूपं प्रतिपाद्यते। तत्र का हानिः इति चेत् यज्जन्यं तन्नश्यं, जन्यपदार्थः यो वर्तते सः यदा कदापि नश्येदेव। तत् सर्वैः ज्ञायते च। यतोहि लोके श्मशानवैराग्यमिति वदन्ति। अर्थात् श्मशाने शवं दह्यमानं दृष्ट्वा सर्वोपि एवमेव गच्छति किल। यदा कदापि अस्माकमपि तादृशकाले, इदानीं मास्तु,
तादृशकाले गमनमेव एवं इदं शरीरं दह्यत एव इति वदन्ति। परन्तु तादृशं वैराग्यं किञ्चित् कालमेव तिष्ठति, परिपूर्णतया न तिष्ठति। अतः विष्णुस्वरूपम् इति चेत् सर्वजगद्व्यापी चेतनः पुरुषः स एव विराट रूपेण अवतीर्य अनेकान् पदार्थान् सृष्टिरूपेण प्रजापति द्वारा इत्यादि रूपेण सृष्टिप्रतिपादितः। अत्र विचारः किं, यतो वा इमानि भूतानि जायन्ते सम्यगेव, येन जातानि जीवन्ति, येन सता तत्र वर्तमानेन चैतन्येनैव सर्वोऽपि जीवति। चैतन्यं यदा भ्रष्टं शरीरात् भ्रष्टमिति चेत् तत्र मन उपाधिकरूपेण चैतन्यम् अन्तः वर्तते। तादृशचैतन्यस्य मन उपाधिः यदा नश्यति, मनोलयेन मोक्षः, मनोनाशेन मोक्षः इत्यादि वदन्ति किल। इदं मनः इतरविषयं व्यापृतं यथा न भवति, केवल अन्तर्गतचैतन्यमात्रे एव विशति, तेन किं भवति, सः वास्तविकतया मनोनाशः इति उच्यते। यदा इदं मनः नश्यति अर्थात् स्ववृत्तिं परित्यजति, मनः इति कश्चन एकः पदार्थः लोके न दृश्यते, लोके अन्तःकरणम् इति तस्य नाम वर्तते। तस्य चतुर्था भेदः कृतः वृत्तिभेदेन। एतद् वृत्तिः परित्यज्य अन्तःकरणं यदा तादृशचैतन्ये लीयते तदा समुक्तो भवति इत्यर्थः। अनन्तरं येन जातानि जीवन्ति, यत् प्रयन्ति अभिसंविशन्ति, प्रयन्ति इति यत् पदं वर्तते एतद् तिङन्तं नास्ति, सुबन्तमेव। प्रयाणं कुर्वन्तः प्रयन्तौ प्रयन्तः इति पुल्लिङ्गे भवति। प्रयतु प्रयति प्रयन्ति, भूतानि इति नपुंसकविशेषणत्वात् नपुंसकविशेषणरूपेण अत्र वर्तते। प्रयन्ति इतो गच्छन्ति, इतो गच्छन्तः सर्वे प्राणिनः यस्मिन् प्रविशन्ति अभिसंविशन्ति, तदाभिमुख्येन तस्मिन्नेव विशन्ति। तथा रन्ध्रसहितघटे वर्तमानं जलं तादृशजलेन सम्बन्धं न परित्यक्तं, सम्बन्धः न परित्यक्तः, अपरित्यज्यैव घटेपि वर्तते। तद्वत् निरन्तरं सर्वव्यापी चैतन्यरूपं मन उपाधिकरूपेण अर्थात् रन्ध्रसहितघटरूपेण मनः तत् प्रतिबध्नाति। एतादृशमेव अहम् इति अहङ्कारः उत्पद्यते मनोमय विज्ञानमयकोशे। प्रथमतः उत्पत्स्यमानः अहङ्कारः इति वदन्ति, अहम् इति भावना उत्पद्यते। तादृशचैतन्ये एव तत् विना नास्ति इति कृत्वा यत्त्रयं अभिसंविशन्ति तत् विजिज्ञासस्व तद् ब्रह्मा इति वरुणः भृगुं प्रति उपदिदेश इति तस्मिन् लक्षणस्वरूपेण प्रतिपाद्यते। तादृशं ब्रह्म नित्यं वस्तु इति बहुत्र वेदे श्रूयते। अन्यत्रापि नित्यपदं वर्तते। तेषां नित्यत्वं पारमार्थिकं नास्ति, किन्तु संकुचितमेव भवति। यतो हि पुराणेषु तादृशविस्तृतिः प्रतिपादिता वर्तते। भवतु नाम अत्र विशेषः कः इति चेत् अद्वैतवेदान्ते वेदान्तः इति चेत् अद्वैतमेव वस्तुतः वक्तव्ये। यतो हि उपनिषत्सु प्रतिपादितं तमौपनिषदं पुरुषं विद्धि औपनिषदं पुरुषं पृच्छामि इत्यादि रूपेण वर्तमानेषु सत्यं ज्ञानम् अनन्तं ब्रह्म इति श्रुतिः ब्रह्मणः स्वरूपं प्रतिपादयति। स्वरूपमिति चेत् सत्यं तत् सत्यत्यच्च अभवतु इति त्यच्छब्देन प्रसिद्धिः प्रतिपाद्यते। सर्वैः अनुभूयते एव चेतनरूपेण। यतो हि सर्वोऽपि तस्य प्राप्तिरपि कुत्र लभ्यते इति चेत् मंत्रपुष्पे प्रतिपाद्यते। पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम्। अत्र वर्तमानः हृदयकोशः सर्वेषामपि पद्मरूपेण अधो वर्तमान पद्मरूपेण पद्ममुकुलरूपेण वर्तते। मंत्रशास्त्रेपि एतत् उत्थाप्य विकास्य तस्मिन् पीठे
देवतां ध्यायेत् इति वर्तते। भवतु नाम तन्त्रशास्त्रस्य वा वेदान्तशास्त्र विरोधो नास्ति यत्र कुत्रापि सर्वेषां शास्त्राणां पुराणानाम् उपनिषदां च वेदानां च यत्रापि विरोधो न दृश्यते। तादृश समन्वयरूपेण क्रियते चेत् अद्वैत वेदांत प्रतिपादितं निर्गुणं परं ब्रह्म सत्यं तच्च ज्ञानस्वरूपम्। एतत् अद्वैत वेदान्ते एव न, पूर्वमीमांसाशास्त्रं द्वैतरूपं। यतो हि कर्ता कर्म उपास्य देवः इत्येतत् त्रितयं वर्तते। त्रिपुटी यदा वर्तते त्रितयं वर्तते इति कृत्वा अद्वैतभङ्गः। परन्तु तैरुच्यते अस्माकं प्रमेयं कर्म, कर्मनिरूपणावसरे एतत् त्रिपुटी अपेक्षते। द्रव्यं मन्त्रः वेदिका इत्यादि सर्वम् अपेक्षते इति कृत्वा एवं उच्यते। परन्तु कुमारभट्टैरपि प्रतिपादितं वर्तते तत्र किमिति शरीरातिरिक्तः जीवः कश्चन वर्तते न वा इति। शरीरातिरिक्तो जीवः वर्तते इति सर्वैः अनुभूयते एव वस्तुतः, यतो हि शरीरं दह्यते तत्र। तथापि ते गतः इति, सः गतः इति एवम् उच्यते। सः कुत्र गतः? शरीरे शरीरमेव आत्मा इति ये मन्यन्ते चार्वाकादयः, तादृशानां सो गतः दिवङ्गतः इत्यादि वाक्यानि नोपलभ्येयुः। उत्तरजन्म नास्ति इति केषाञ्चित् मतम्। उत्तरजन्म नास्ति इति चेत् पूर्वजन्मापि नास्ति इति वक्तव्यं। पूर्वजन्म नास्ति चेत् गर्भे वर्तमानस्य पुरुषस्य रोगादिकम् अपमृत्युः, गर्भस्रावः इति चेत् अपमृत्युरेव खलु वक्तव्यः। एतादृशं कथं लभ्यते? पूर्वं पाप पुण्यादि अभावे जीवस्य उत्पत्तिः अङ्गीक्रियते तेषु मतेषु, परन्तु नास्ति। जीवः अपि अजो नित्यशाश्वतोऽयं पुराणः इति ब्रह्मणः यल्लक्षणं प्रतिपादितं तदेव, परन्तु जीवत्वमापन्नः मन उपाधिरूपेण इत्येवं क्रमेण परिशील्यमाने वस्तुतः वेदान्तसिद्धान्तः अर्थात् वेदान्तशब्दस्यापि उपनिषत् इत्यर्थः। वेदशिरोभूते अग्रे वेदस्य अग्रभागे वर्तन्ते इति कृत्वा तादृश उपनिषत्सु उपनिषत्स्वेव न सर्वे वेदा यत्पदमामनन्ति इति च वेदे वर्तते। वेदैश्च सर्वैरहमेव वेद्यः इति भगवद्गीतायामपि वर्तते इति कृत्वा प्रस्थानत्रय भाष्यं शङ्करभगवत्पादैः निरूपितं वर्तते उपनिषत् प्रतिपादित अर्थस्य निर्णयाय। वेदैश्च सर्वैः अहमेव वेद्यः इत्यत्र किञ्चिदिव विचारणं कर्तव्यम्। पूर्वभागे कर्मणः एव खलु विचारः प्रतिपादितः, सिद्धान्तः कृतः। तदर्थमेव कल्पसूत्राण्यपि प्रतिपादितानि बहूनि। केवलं कृष्णयजुर्वेदस्यैव 6 कल्पसूत्राणि वर्तन्ते। यथा यथा यज्ञकार्यः तादृशयज्ञेषु कीदृश अनुष्ठानं कर्तव्यम् इत्यादिरूपेण। परन्तु तत्रापि तत्र तत्र दृष्टान्तरूपेण अहोस्वितु अस्माभिः यत् उपास्यते तस्यापि साक्षात् परब्रह्मत्वरूपेण अर्थात् प्रतीकोपासनरूपेण इत्यादि पूर्वकाण्डे बहुधा प्रतिपादितम्। यतो हि अहं वेदभाष्ये आचार्यः इति सर्वैः उच्यते। अस्तु, मम यत् ज्ञानं वर्तते तत् स्वल्पं वा बहु वा अन्यो विषयः। तत्र प्रतिपादितेषु वेदभाष्य विषये विद्यारण्यश्रीचरणैरपि अयमेव दृष्टान्तः तत्र प्रतिपादितः। एकमेव उदाहरणं दास्यामि। पूर्वकाण्डेपि परब्रह्मैव प्रतिपाद्यते इत्यत्र अग्निविषये य इमा विश्वा भुवनानि जुह्वतु इत्यादिरूपेण कश्चन अनुवाकः वर्तते। तत्र सर्वाणि विश्वानि जुहोति परमात्मा स्वस्मिन् इत्यस्मिन् अर्थे तत्र मन्त्राणां तात्पर्यं वर्तते। वाजपेयप्रकरणे यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति इत्यस्य य इमा विश्वा भुवनानि जुह्वतु इति कर्मकाण्डे प्रतिपादितमन्त्रस्यापि ऐक्यं वर्तते। तत्र भेदो नास्ति, अर्थभेदः। अनन्तरं वाजपेयप्रकरणे अयं विषयः वर्तते। श्यामा एकरूपा भवन्ति इति एकं वाक्यं। श्यामाः अर्थात् श्यामवर्णाः
एकरूपाश्च समान शरीर परिमाण रूपेण वर्तमानाः तत्र पशवः स्युः इति। अत्र तावत्पर्यन्तं विधिः अनुष्ठानं तत्सर्वं कर्तुं शक्यते सम्यगेव। तदनन्तरम् एकम् अर्थवादवाक्यं नाम प्रशंसावाक्यं वर्तते। किमिति? एवमेव हि प्रजापतिः समृद्धैः इति वर्तते। प्रजापतिशब्देन अत्र सृष्टेः पूर्वं वर्तमानं परं ब्रह्म लक्ष्यते इति विद्यारण्यश्रीचरणैः व्याख्यातं। परं ब्रह्म कीदृशं? यतो हि मया एवम् उच्यते, पूर्वकाण्डेपि परं ब्रह्मैव प्रतिपादितं। तत्र उदाहरणमुखेन कीदृशं? प्रजापतिः नाम सृष्टेः प्राक् वर्तमानं परं ब्रह्म। तादृश परं ब्रह्म कीदृशं वर्तते इति चेत् अन्यत्र श्रुतौ तम आसीदेतदग्रे प्रकेतम् इति अन्यश्रुतिः वर्तते, तमोरूपेण वर्तते। तमोरूपेण वर्तमानमिति चेत् किं स्यामः इति तस्य उदाहरणं तमः श्यामरूपेण वर्तते इति। यद्यपि नैयायिकाः तमः इति अन्यः पदार्थो नास्ति, ज्योतिषः अभाव एव इति अभावे अन्तर्भावयन्ति, परन्तु तन्न समीचीनं। यतोहि तमोदेवताक यागाः अपि विहिताः वर्तन्ते। अतः तमसः स्वरूपं नीलं तमः तमो नीलमास्थिता इत्यादि ऋग्वेदप्रमाणेन च श्यामरूपत्वं नीलरूपत्वं तस्य प्रतिपादितं वर्तते। तादृशं रूपं तम आसीदेतदग्रे प्रकेतम् इत्यत्र वर्णनीयं वर्तते परब्रह्मणः स्वरूपम्। अर्थात् किमपि नास्ति, ज्योतिरपि नास्ति चेत् तमः आयात्येव। अतः श्यामत्वम् एकरूपा भवन्ति इति पुनः एकरूपा भवन्ति इत्यत्र एकमेवाद्वितीयं ब्रह्म इति प्रतिपादित ब्रह्मणः स्वरूपम् एकमेव वर्तते इति कृत्वा अत्र पशुवोऽपि एकरूपा भवेयुः प्रजापतिदेवताकत्वात् इत्येवं वर्णनम्। एवञ्च पूर्वकाण्डेपि ब्रह्मणः एव स्वरूपं साक्षात् प्रतिपादितं दृश्यते। उत्तरभागे उपनिषत्सु साक्षात् तस्य स्वरूप प्रतिपादने परिश्रमः वेदैः कृतः। अन्ततो गत्वा तत्र विचारयन्ति अवाङ्मानसगोचरं ब्रह्म वाचाम् अगोचरं। तर्हि उपनिषद्भिः कथं प्रतिपाद्यते? अयमपि भागवते श्रुतिगीतासु प्रथमः प्रश्नः। शब्दः यङ्कमपि व्युत्पत्ति निमित्तं स्वीकृत्य घटः घटित्वा घटो जातः। यत्र घटनं वर्तते तस्य घट इति नाम। घटत्वं निमित्तीकृत्य घटनं निमित्तीकृत्य घटशब्दः प्रतिपादितः इत्येवम् अर्थो वर्णनीयः। इत्येवं वर्ण्यमाने परमात्मनि कोऽपि धर्मो नास्ति, निर्धर्मकः पुरुषः इति परमात्मनः स्वरूपं निर्गुणः निरञ्जनः अव्ययः शाश्वतः शुद्धः इत्यादि रूपेण वर्णितं वर्तते परब्रह्मणः स्वरूपं। तर्हि परमात्मनि किं धर्मः तत्र वर्तते इति प्रश्नः। इति परमात्मनि कोऽपि धर्मो नास्ति, निर्धर्मकः निर्गुणः कोऽपि गुणो नास्ति इति चेत् कथं व्यवहारे तस्य ज्ञानमिति चेत् वेदा अपि यत्किञ्चित् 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 वर्णयित्वा अन्ततो गत्वा नेति नेति वाक्यैः परमात्मनः स्वरूपं प्रतिपादयन्ति वेदाः। वेदैरेव प्रतिपाद्यं ब्रह्म, तदपि समीचीनं। परन्तु केन रूपेण केन शब्देन सत्यं ज्ञानवन्तं ब्रह्म इत्युक्ते परमात्मनः स्वरूपं ज्ञातं भवति वा? अथापि सत्यत्वरूपो धर्मः तत्र वर्तते इति सत्यम् इत्येवं प्रतिपादयन्ति केचन। परन्तु तदपि नास्ति। सर्वं ब्रह्म परमात्मा इत्यः सर्वं जगन्मिथ्या, जगति वर्तमानं सर्वं मिथ्या इति खलु वर्तते। अतः उपनिषत्सुपि सत्यम् इत्यत्र सत्यत्वविशिष्टम् इति न अर्थः वक्तव्यः। मनुष्यत्वविशिष्टो मनुष्यो भवति। एवमत्र सत्यत्वविशिष्टः सत्यं भवति इति न वक्तव्यं। सत्यत्वमपि मिथ्याकोटौ प्रविशति। एवं ज्ञानस्वरूपं तस्य स्वरूपमेव ज्ञानं किञ्चित् विषयकं न भवति।
अर्थात परमात्म विषयकं ज्ञानम् इति न वक्तव्यम्। परमात्मैव ज्ञानस्वरूपः इत्येवं प्रतिपाद्य अनन्तत्व विषये तावत् लोकः सर्वोऽपि तत्प्रतिपादनायैव तस्माद्वा एतस्मादात्मना आकाशः सम्भूतः इत्यादि वाक्यानि अनन्तरं पठितानि अनन्तस्वरूपनिरूपणाय। एतत् सर्वं सम्यक् व्याख्याय उपनिषदां व्याख्यानं निश्चयरूपेण वर्तमानं निर्णयरूपेण ज्ञातव्यं च आचार्यैः प्रतिपादितं शङ्करभगवत्पादैः। तदनन्तरं ब्रह्मसूत्राणि तदपि भाष्यं भगवद्गीता उपनिषत् ब्रह्मसूत्रम् इति त्रयस्यापि तैः व्याख्यानं भाष्यानि कृतानि। तत्र किं जातं भगवद्गीता गीता भाष्यं उपनिषत् भाष्यं ब्रह्मसूत्र भाष्यं। ब्रह्मसूत्रेषु सूत्रकारः व्यासः भगवान् महर्षिः साक्षात् नारायणस्यैव अवतारः। अतएव सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः इति भाष्यं विना सूत्राणाम् अर्थं ज्ञातुमपि न पारयामः। यस्य सूत्रस्य यस्य अधिकरणस्य विषयवाक्यं कीदृशं कस्मिन् वेदे कस्मिन् कस्याम् उपनिषदि वर्तते इति ज्ञातुं न पारयामः। तत् सर्वं तत्र संयोज्य सूत्रभाष्ये सम्यक्तया निरूपितं। तत्र वर्तमानाः वेदान्तिनः प्रत्येकतया वेदान्तिनः तत्र महान्तं परिश्रमं स्वीकृत्य तादृश अर्थविचारं कृतवन्तः। तत्रापि सर्वेषां वेदान्तानां परब्रह्मणि तात्पर्यम् इत्येव निरूपणाय अस्माभिः भाष्यं लिख्यते इति वदन्ति शङ्करभगवत्पादाः। एवं वेदान्तविज्ञानं मोक्षार्थिनां कृते तेषु अधिकारः कः इत्यत्र निरूपणावसरे च अथातो ब्रह्मजिज्ञासा इत्यत्र अथशब्दार्थः महान् विचारितः। वस्तुतः एतत् सर्वं बन्धं कथमायाति, बन्धं कथं लोके सर्वैः अनुभूयते इति चेत् तैरुक्तम् अध्यासः कारणं। अध्यासो नाम अतस्मिन् तद्बुद्धिः। अहम् इति सर्वोऽपि वदति, भवान् त्वम् इति सर्वोऽपि वदति। अत एव युष्मदस्मत्प्रत्ययगोचरयोः इत्यारभ्य अध्यासभाष्यमिति प्रत्येकतया उपोद्घातरूपेण तत्र वर्तते। तद् ज्ञायते चेत् सर्वोऽपि वेदान्तः ज्ञात एव भवति, वस्तुतः वर्तते। यतः एकं वाक्यम् अध्यासः इति पदं तत्र विचार्यते। अतस्मिन् तद्बुद्धिः अध्यासः इति वक्ष्यामः, वदामः इति वदति। अतस्मिन् तद्बुद्धिः इति यदा स्वीकुर्मः, अहम् इति इदानीं मया उच्यते। प्रमादवशात् हस्तो वा पादो वा भग्नश्चेत् तदपि तदापि अहमित्येव खलु उच्यते। कः अहं शब्दार्थः? वस्तुतः परिशील्यमाने सर्वैरपि ज्ञायते एव अयं विषयः। यतोहि अर्थतो इदं मम वस्त्रम् इति यदा वदामः, मम यद्वर्तते तदहं न भवामि। अद्य एतत् रागं धृतं, श्वः अन्यत् रागं ध्रियते चेत् अहं विपर्यस्तं वा? नास्ति। यथा वस्त्रं तथैव शरीरम्। इदं मम शरीरम्, इदं मम मनः, अयं मम प्राणः इत्येव खलु वदन्ति। अत एव अन्नमय प्राणमय मनोमय विज्ञानमय आनन्दमय कोशाः इति पञ्चकोशाः वर्तते तत्र प्रतिपादिताः वेदे। अन्नमय शरीरं तावत् भौतिकमेतत्, पाञ्चभौतिकं। तदनन्तरं वायुरूपं प्राणमयकोशः। तदर्थं विचारः क्रियते चेत् महान् कालः अपेक्षते। वायुसञ्चरणेनैव सर्वमपि शरीरं चेष्टते। वायुसञ्चारः यदि भग्नः स्यात्, पक्षवातः इति वदन्ति किल लोके, तर्हि अयं बाहुः एवं पतति, न चलति स्वयं। एवं रूपेण उत्थापनं कर्तव्यं हस्तस्य। अतः वायुरूपेण वर्तमानः अन्यः कोशः अन्तर्वर्तते, अन्नमय प्राणमय। तदनन्तरं विज्ञानानुसारेण खलु मनसि संकल्प्य करो खलु यत्किंचित् करोति। मनसि संकल्प्य यद्धि मनसा ध्यायति तद्वाचा वदति इत्येवं कुत्रचित् मनसि संकल्प्य तमेव विषयं वाचा वदेत्। मनसि संकल्प
परित्यज्य किमपि वक्तुं न पारयति। यथा सुप्तः निद्रायाम् अवस्थितः किमपि वदति वा? कुतो वा? मनः तस्मिन् समये चैतन्यात् किञ्चित् पुरीतति प्रविष्टं वर्तते। पुरीतति प्रविष्टं मनः आलोचयितुं न शक्नोति, यतोहि चैतन्यसम्बन्धो नास्ति तस्मिन् समये। चेतना तु किञ्चिदिव विभज्यते निद्रासमये, अतः तदा किमपि वक्तुं न पारयति। यदा पुनः उत्थितः जागृतः वर्तते तस्मिन् समये सम्यक्तया आलोच्य एवम् एवम् इति वदति। एवञ्च मनोमय, तदनन्तरं विज्ञानमयः। विज्ञानमयकोशे ज्ञानं वर्तते चेत् तदेव खलु मनसि चिन्तयितुं शक्नोति। इदानीम् अस्माभिः अमेरिकादेशः न दृष्टः इति चिन्तयन्तु, अस्मादृशैः प्रायः इतरदेशगमनं न क्रियते। तर्हि अमेरिकादेशे वर्तमानं वस्तु मया चिन्तनीयमिति चेत् शक्यते वा? ज्ञानं वर्तते, पूर्वं दृष्टं चेत् तज्ज्ञानं स्मृतौ वर्तते इति कृत्वा तत् मनसि चिन्तयितुं शक्नोति। तदेव भगवद्गीतायां विषयसङ्गः न कार्यः इति प्रत्येकतया 4 श्लोकाः तत्र प्रतिपादिताः, तेन बुद्धिनाशात् प्रणश्यति पर्यन्तं। विषयसङ्गः इति चेत् विषये प्रथमतः दर्शनं, तदनन्तरं तस्य स्मरणं चिन्तनम् इति चेत् अदृष्टस्य चिन्तनं कथं क्रियते? अतः ज्ञाने वर्तमानमेव वस्तु मनसा विचिन्त्यते इति कृत्वा विज्ञानमयकोशः। विज्ञानमात्रेण विज्ञानमिति चेत् लौकिक वस्तुविषयक विज्ञानम् इति कुत्रचन भाष्ये लिखितम्। अनन्तरम् आनन्दमयकोशः। आनन्दमयकोशस्य सम्बन्धादेव एतन्मनः विज्ञानम् इत्यादि सर्वं प्रवर्तते। आनन्दमयकोशे वर्तमानं कीदृशं? तत् केवलं ज्ञानस्वरूपं, विषयं नास्ति। मीमांसायामपि कुमारलभट्टाः अयम् अमुं विषयं वदन्ति, यतोहि शास्त्रान्तरसंवादाय पूर्वमीमांसा उदाह्रियते अत्र मया। तत्र किमुक्तं? सर्वं सविषयं ज्ञानं, सर्वत्रापि अयं ज्ञानवान् इति यदा वक्ष्यामः कस्मिन् विषये इति प्रश्नः आयाति। गणितशास्त्रे, अहोस्तु अन्यस्मिन् सामाजिकशास्त्रे इत्येवं वदामः। परन्तु परब्रह्मज्ञानस्वरूपस्थितौ तत्र आत्मज्ञानादन्यत्र इति लिखन्ति। आत्मज्ञानस्तरे विषयो नास्ति, केवलं ज्ञानमेव। तादृशज्ञानं परमात्मनः स्वरूपं, तत्र विषयाः सर्वे अन्तर्भवन्ति अनन्तरं। वस्तुतः तद् केवलं ज्ञानस्वरूपम् इति सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र स्तरेपि व्याख्यातं दृश्यते। एवं निरूप्य परब्रह्मणः ज्ञानं यथा भवति तथा वक्तव्यमिति चेत् अयं परमात्मा इति यः अहं परमात्मानं जानामि इति यः कोऽपि वदेत् चेत् सः परमात्मज्ञानवान् न इत्येवम् अर्थः स्वतौ प्रतिपादितः। तदर्थं किमुक्तं? ज्ञानवान् इति न, ज्ञानमेव स्यात्, ज्ञानस्वरूपमेव स्यात् अयं जीवोऽपि इत्येवं निरूप्य तेषु सूत्रभाष्येऽपि महान्तं पराक्रमं प्रदर्शयाञ्चक्रुः श्रीचरणाः जगद्गुरवः शङ्करभगवत्पादाः। तदनन्तरम् एतत् केवलं चतुर्विध अधिकारः येषां वर्तते। मुमुक्षुत्वं, नित्यानित्यवस्तु विवेकः, वैराग्यम् इत्यादिरूपेण प्रतिपादितं चतुर्विध अधिकारः। तादृश अधिकारवताम् अयं विषयः। अथातो ब्रह्म जिज्ञासा इत्यत्र अथ शब्दस्य चतुर्विध अधिकार प्राप्ति समनन्तरम् इत्यर्थः वर्णितः भवति। एवं क्रमेण अन्ततो गत्वा बहु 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 विषयाः केवलं वक्तव्यमिति चेत् एकस्यां होरायां सर्वं प्रतिपादयितुं शक्यते वा? स्वप्नाधिकरणे प्रतिपादितं। दिवैव रात्रिं पश्यति, दिवैव सुप्तः सन् स्वप्नमनुभूय रात्रिं पश्यति इति चेत् दिवैव इति प्रतिपादनेन यथा अस्माकं देशे दिवा भवति
तस्मिन् समये सुप्तः अथवा रात्रौ सुप्तः स्वप्ने दिवाभागं पश्यति। अर्थात अत्रैव इति प्रतिपादनेन अत्र दिवा अत्र रात्रिः यदा भवति तदैव दिवा दिवैव रात्रिः रात्रिरेव देशान्तरेषु वर्तते किल। अतः अत्रैव पश्यति इत्यनेन इतरदेशेषु अत्र च सूर्यगमनभेदेन दिवारात्रिभेदः वर्तते। अत्र दिवा तत्र रात्रिः अत्र दिवा भवति इति शास्त्रानुसारेणैव तथा प्रतिपादितम्। इतरदेशान् द्रष्टुमैव तत्र देशाः वर्तन्ते इति न चिन्तनीयम्। यतोहि वेदे सर्वत्र भूमण्डलस्य स्वरूपं तत्र प्रतिपादितं दृश्यते। भवतु एतादृश विचारान् कृत्वा समीचीनतया मोक्षोपायं यथा जानाति तथा उपदेशः आचार्यैः कृतः इति कृत्वा तेषां नमोवाकं प्रशास्महे इति पूर्वकैः प्रतिपादितं। तत् केवलं तादृशमात्रमेव कर्तुं वयं प्रभवामः। यतोहि तच्छिष्यवतु तत्र परिचर्यां कर्तुं न वयं शक्नुमः। इदानीं तेषां प्रत्यक्षतया भानं नास्ति। विष्णुरूपेण इति चेत् सर्वत्र प्रतिपादिते एव। ईश्वरो वा भवतु विष्णुर् वा भवतु तयोर्भेदः न वक्तव्यः इति श्रुतिवचनं वर्तते। ईश्वरे विष्णौ अर्थात् शङ्खचक्र गदाधारी विषये शूलपाणि विषये भेदः वर्तते, तारतम्यं वर्तते इति यदि चिन्तयेत् तर्हि प्रजापतिना अस्माकं सृष्टौ यत् आयुः अत्र लिखितं वर्तते तादृशम् आयुः भग्नं भवति अपमृत्युर्भवति इति तत्र सिद्धान्तो वर्तते। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुः विष्णोश्च हृदयं शिवः इत्येतावत्पर्यन्तं सर्वैः लोके उपन्यासरूपेण प्रतिपाद्यते। अनन्तरं वर्तते अन्यः श्लोकार्थः यथा तरन्न पश्यामि तथा मे स्वस्तिरायुषी इति वर्तते। यथा येन प्रकारेण यावत् दृढतया तयोर्भेदो नास्ति इति चिन्त्यते तादृशभेदाभावे सति अस्य आयुषि स्वस्ति भवति क्षेमो भवति अत्र प्रतिपादितम्। महाभारते अस्य विषये अपमृत्युः कथमायाति इति प्रश्ने धर्मराजस्य प्रश्ने भीष्माचार्यः समाधानं ब्रूते शिवविष्णोः भेददृष्टिः अपमृत्यवे कल्पते इति प्रतिपादितम्। अतः सर्वं व्यापि परमात्मनः स्वरूपं यदा वयं जानीमः सर्वाणि पुराणानि प्रमाणानि भवन्ति। अतएव केषाञ्चित् मतेषु सात्विकपुराणानामेव प्रामाण्यम् अन्येषां पुराणानां प्रामाण्यं नास्ति इत्येवं व्यासकृतग्रन्थेष्वेव अर्थचरति न्यायरूपेण एतेषामेव पुराणानां प्रामाण्यम् अन्येषां नास्ति इति चेत् तद्वत् भवति अर्थचरतीयन्यायः। अनन्तरं लौकिकपुरुषाणां नाम मोक्षार्थी भिन्नानां वस्तुतः सर्वेपि मोक्षार्थिन एव। यतोहि दुःखरहितं केवलं दुःखरहितः केवलम् आनन्दः यत्र भवति स मोक्षः इति प्रतिपाद्यते। परन्तु दुःखसहिते लोके वर्तमानानां जीवतां पुरुषाणाम् एतेषां भिन्न कामाः जायन्ते एव। यतोहि यथा प्रयाणे क्रियमाणे मध्ये एकत्र वसतिः कृता भोजनार्थं तत्र भोजनपाकाय यानि वस्तूनि अपेक्षन्ते तानि सर्वाणि तत्र सम्पादनीयान्येव। तद्वत् महाप्रयाणे अयं इदं जन्म एका वसतिः इति स्वीकर्तव्यम्। अनन्तकालप्रमाणस्वरूपे मोक्षपर्यन्तम् अयं प्रयाणं करोति इत्यर्थः। सृष्ट्यादिप्रभृत्यपि जीवत्वेन उत्पद्यमान स्थितिमारभ्य एतावत्पर्यन्तं। कदा वा इति चेत् पूर्वसृष्टावपि वयं मत्तामहे वा न ज्ञायते। इदानीं सृष्टौ उत्पत्तिः प्रजापतिना सृष्टाः इति प्रजापतिसृष्टिमारभ्य एतावत्पर्यन्तं प्रयाणं कृतम्।
यावत्पर्यन्तं क्रियते इदं प्रयाणम् इति चेत् मोक्षपर्यन्तं। यदा मोक्षः लभ्यते तदा प्रयाणानि न वर्तन्ते। यतोहि मृत्युर्नास्ति जन्म नास्ति, जन्ममृत्युराहित्यम् इति तत्र वदन्ति। भवतु नाम एतेषां मध्ये मध्ये वसतौ यानि यानि कार्याणि अवश्यं कर्तव्यानि वर्तन्ते तादृशरूपेण इह जन्मनि उत्पन्नः अस्य पुत्रोत्पत्तिः अपेक्षिता। यतोहि एतद्वंश ऋण अपाकरणाय एवं वदामः किल। एवं बहवः कामाः वर्तन्ते, तेषां तत्तद्गुणरूपेण अर्थात् सगुणस्वरूपेण वर्तमानाः देवाः उपासनीयाः। तदर्थं तैः भजगोविन्दश्लोकप्रभृति सर्वेषु देवेषु षण्मतेषु अर्थात् शैव वैष्णव सौर्य गाणपत्य इति वक्तव्यं। न इत्यस्य दीर्घः न याति व्याकरणशास्त्रानुसारेण। अनन्तरं शाक्तेय कार्तिकेय कुमारस्वामी तत्र षण्मतानि इति। एतेषु षण्मतेषु सर्वेषां देवानां स्तुतिरूपेण तैः प्रतिपादितानि वर्तन्ते। एतादृशस्तुतिरूपैः उदाहरणतया वक्तव्यमिति चेत् कनकधारास्तवः इति एकः स्तवः तैः कृतः बाल्ये एव, न तु सन्न्यासस्वीकारानन्तरं। यदा अयं भिक्षुर्जातः अर्थात् ब्रह्मचारी भिक्षाटनार्थं गतः तस्मिन् समये प्रवृत्तः अयं वृत्तान्तः। तस्य मन्त्रशास्त्रे प्रवेशः जातः। यथा कमलालया मन्त्रः एका ऋक् श्रीसूक्तस्य एकः श्लोकः कनकधारायाः। कनकधारा स्तोत्रस्य श्लोके अर्धभागं प्रथमतः अर्धभागम् अनन्तरं कमलालया मन्त्रः अनन्तरं श्रीसूक्तस्य एका ऋतु अनन्तरं पुनः कमलालयायाः मन्त्रः अनन्तरं पुनः कनकधारायाः अर्धश्लोकः उत्तरार्धश्लोकः इत्येवं क्रमेण पठन्तः मया दृष्टाः। तस्य अङ्गन्यासकरन्यासादिरूपेण कृत्वा इदं मन्त्रशास्त्रसदृशं स्तोत्रं तैः कृतम्। यतोहि तस्य तादृशस्तुतिमात्रेण महालक्ष्मीः साक्षात् वर्षरूपेण कनकं तत्र अवर्षयत् इति चेत् फलं ज्ञायते एव किल। बहुभिः अनुभूयते च नाहं देहो नेन्द्रियाण्यन्तरङ्गः इत्यादि आरभ्य कश्चन स्तोत्रं किञ्चन स्तोत्रं तैः लिखितं वर्तते। तदेतत् आत्मनि धारणेन अर्थात् तदर्थविचारणरूपेण यदा अयं वर्तते, देहः नाहम् इन्द्रियाणि नाहं मनः नाहम् इति अहङ्कार परित्यागरूपेण अत्रापि अध्यास एव। अतस्मिन् तद्बुद्धिः यत् मनः इन्द्रियाणि शरीरं प्राणाः इत्यादि सर्वं तस्मिन् आत्मभावः एतैः क्रियते। तस्मिन् आत्मभावः अतस्मिन् तद्बुद्धिरेव। आत्मा इति चेत् शुद्धचैतन्यमित्येव वर्णितं किल। अतः एतादृश भावनया यदि तिष्ठामः शरीरे वर्तमान रोगादिना जन्यं यत् दुःखं तत् विस्मृतं भवति। मयाप्यनुभूतम् एकवारं वृश्चिकदंशने नाहं देहो नेन्द्रियाण्यन्तरङ्गः इत्यादि भावनया तादृश समये वृश्चिकबाधा मां न पीडते न बाधते इत्येवम् अनुभवः मापि वर्तते एकस्मिन् बाल्ये। अस्तु नाम एतादृश स्तोत्रैः अद्वैतस्तोत्राणि कृतानि। विष्णु ईश्वर इत्यादि स्तोत्र शिवानन्दलहरी इत्यादि विष्णुपादादि देशान्त पूजन स्तोत्रमिति वर्णनं कृतं। विष्णोः पादादि प्रभृति केशपर्यन्तं सर्वं चतुष्षष्ट्युपचारश्लोकाः कृताः। तत्र इदं रहस्यं मया दृष्टं यत् चतुष्षष्ट्युपचारेषु मन्त्रपुष्पमिति पूजायाम् अन्तिमः उपचारः क्रियते लोके। तत् कुत्र दातव्यमिति चेत्
पादयोः मन्त्रपुष्पं समर्पयामि इति वदन्तो दृश्यन्ते पुरोहिताः परन्तु मन्त्रपुष्पमिति शिरसि पुष्प अभिषेकरूपेण अञ्जलिना गृहीत सर्वैः पुष्पैः ईश्वरस्य नाम उपास्य देवतायाः शिरसि प्रक्षिपेत् मन्त्रपुष्पम् इति तत्र एवं धर्मशास्त्ररहस्यानि अपि च कर्मणः रहस्यानि इत्येतत् सर्वं संयोज्य तेषु तेषु यत अतिसुलभतया तत्र पंडितेषु एका वार्ता वर्तते यदि कालिदासः शंकर भगवत्पादात् पूर्वं नोत्पन्नः स्यात् कालिदासस्य नाम एतादृशं प्रसिद्धं न भविष्यति इतः बहूनि अलङ्काररूपाणि वा अन्यद्वा एकं श्लोकम् उदाहरिष्यामि कनकदुर्गानन्दलहरी इति एकं स्तोत्रं शङ्करभगवत्पादैः रचितं वर्तते तत्र तैः उत्प्रेक्षा कृता कीदृशम् अलङ्कारं कोऽपि एतादृशम् उत्प्रेक्षां कर्तुं शक्नुयाद् वा इति विचिन्त्यते तत्र जितोऽहं पार्वत्याः मृदुतर वच जितोऽहं पार्वत्याः मृदुतर वचोभिः अति मधुरतया अति मृदुतया उच्यमान पार्वत्याः यानि वचनानि वर्तन्ते तैः अहं जिहतः इति शुकः नाम ज्ञायते किल चिलुका इति आन्ध्रभाषायां वर्तन्ते तादृश शुकः अहं जितः इति नमस्करोति परन्तु कथं दृप्यसि अम्बाधरसमतया बिम्बकथया लोके बहुभिः वर्ण्यते बिम्बम् अर्थात् दण्डकाय इति आन्ध्रभाषायां वर्तते तत् पक्वं चेत् अति रक्तरूपेण इदानीं यथा लोके ओष्ठयोः लिप्स्टिक् रूपेण अलङ्क्रियते तत् तादृश अलङ्कारं विनापि स्वयं रक्तरूपेण वर्तेते ओष्ठौ इति कृत्वा विशिष्य अधरबिम्बरूपेण अहं अधरोष्ठरूपेण अहं समाना इति बिम्बः गर्वं प्राप्नोति अहं जितः त्वमपि जित एव तथापि अहं तेन समानः इति गर्वं प्राप्नोषि इति कृत्वा अयं शुकः किमकरोत् चञ्च्वा कथं दृप्यश्चम्बाधरसमतया बिम्बकथया इति क्रोधात् चञ्च्वा दलित रक्तवदनः चञ्च्वा तं बिम्बम् एवं विदलितम् अकरोत् तेन किं जातं पक्वं बिम्बं रक्तरूपेण वर्तते तद् अन्तः अपि रक्तसदृशः रसः वर्तते शुकस्य चञ्चु भागे तत् यदा एवं भग्नम् अकरोत् तस्मिन् समये तादृश रक्तिमा लेपिता इव जाता अतः शुकस्य चञ्चुः रक्तरूपेण वर्तते एवम् ईदृशवर्णनं तैः तत्र कृतम् इति क्रोधात् चञ्च्वा दलितवदने रक्तिमयुतः शुकोऽयं विज्ञानी खलु भगवती कनकदुर्गे भगवती इति तत्र शुकः अयं विज्ञानी श्लेषः लोके विज्ञानरूपेण उत्पत्तिमात्रेणैव अहं साक्षात् ब्रह्मैव इति ज्ञानं शुकस्यैव वर्तते शुकः उत्पत्तिमात्रेण मुक्तो जातः तर्हि इदानीम् अस्माभिः भागवत प्रवक्ता शुकः इत्यादि कथमायाति इति चेत् व्यासस्य प्रार्थनया ईश्वरेण छायाशुकः उत्पादितः अयं शुकः एतत् सर्वं कार्यम् अकरोत् वस्तुतः शुकः महाभारते प्रसिद्ध्यमाने साक्षात् उत्पत्तिमात्रेणैव षोडशवर्षप्रायो जातः एवं गच्छन् वर्तते अत एव तत्र पुत्रे तन्मयतया हरवोभिनेदुः
व्यासः पुत्रवियोगेन यथा पुत्रमनुसरन् गच्छन् वर्तते पुत्रा इति सम्यक्तया भाषं कृतवान् तत्र सर्वान्तर्यामित्वात् ज्ञानिनः सर्वान्तर्यामित्वं तत्र प्रतिपादितं वर्तते तरवः वृक्षाः किं भोः पितः इति समाधानं दत्तवन्तः इति एतादृश सुखोऽयं विज्ञानी क्रियान् अलङ्कारः श्लेषः सर्वमपि तत्र योजितं वर्तते अनन्तरम् अतिसुलभतया ज्ञातुं भज गोविन्दं गोविन्दं भज बोडवते किमिति सर्वेपि जानाति किल एतत् पदेषु वर्तमानः अर्थः तत्र गोविन्दशब्दस्य अभिप्रेतः अर्थः एतादृशो वर्तते गवाम् इन्द्रः इति वस्तुतः तस्य स्वरूपं गवाम् इन्द्रः चेत् गोशब्दस्य वेदाः अर्थः वाचः अर्थः किरणाः अर्थः अनन्तरं सामान्यतया गावः अर्थः सर्वदेवता अधिकरणभूता गौः इत्येवं क्रमेण एतादृशरूपेण नृसिंहस्वामी विषये किमुक्तं तैः नृसिंहस्वामी इत्यादिरूपेण बहुषु सर्वेषु देवेषु कीदृशी भक्तिः प्रतिपादनीया इति प्रतिपादितम् अनन्तरम् इदमेकं रहस्यं भक्तिः नाम का जीवात्मैक्यानुसन्धानं जीवः आत्मा इति भिन्नरूपेण वर्तते इति न चिन्तनीयं तदुभयम् एकमेव इत्यनुसन्धानं यद् वर्तते सा भक्तिरित्युच्यते इति मोक्षसाधनसामग्र्यां भक्तिरेव गरीयसी इति लोके प्रतिपादिता वर्तते तत्र अयं श्लोकः प्रसिद्धो वर्तते तत्र जीवात्मा मोक्षसाधनसामग्र्यां भक्तिरेव गरीयसी इति वदन्तः उत्तरार्धे भक्तिर्नाम का इति प्रतिपादयन्तः जीवात्मैक्यानुसन्धानम् अहमेव जीवः ब्रह्मास्मि नान्यत् किञ्चन इत्यातादृश अनुसन्धानं यद्वर्तते सैव भक्तिसिद्धेन उच्यते केवलं नाममात्रभजनेन आहोस्वित पूजादिभजनेन इत्येतादृशं नास्ति आत्मैक्यानुसन्धानमेव भक्तिः इत्येवम् इति वेदान्तसिद्धान्तम् अपरित्यज्यैव सर्वत्र मार्गे सर्वं प्रतिपादयन्तो दृश्यन्ते तादृशवचनैः किं भवति सर्व देवतासु वर्तमानः आत्मा एक एव भिन्न भिन्न रूपेण उत्पत्तिः जगत्सृष्टिक्रमः भवेदेव तेषां कर्मानुगुण फलभोगाय तादृश परमात्मनि अंतर्भूतानां जीवानां कर्मफलानुभवाय तादृशकाले समागते सृष्टये प्रथमतः तस्य महाभूतस्य परमात्मनः मनसि मनसि कामः समवर्तत इत्यादि श्रुति प्रतिपादितं कामः अहं सृजेयमिति जगत्सृष्टिः भवेत् इत्यादि चिन्तनं यदा आत्मज्ञानपर्यन्तं न गच्छति जीवः तदा केवलं कर्मफलानुभवः अत्र प्रतिपाद्यते एतादृश कर्मफलानुभवे विशेषः अयं दृश्यते किमिति यद्यत् पूर्वकर्म कृतं तदनुसारेण इदानीं फलभोगः भवति फलभोगे अस्माकम् अधिकारो नास्ति वेदान्तसिद्धान्ते कर्मणि अनुष्ठीयमाने तत्र तावत् चित्रदर्शनार्थं सिनेमा हाल् गन्तव्यं वा आहोस्वितु गृहे तिष्ठन् ईश्वरपूजां कुर्याद् वा इत्यत्र अस्माकमेव स्वातन्त्र्यं स्वतन्त्रः कर्ता यत्र कुत्रापि दर्शनेषु वर्तमानेषु निर्णयेषु विभेदं न प्रतिपादयन्ति एतादृश परस्पर विरोध परिहार रूपेण वेदांत विज्ञानं लोकस्य क्षेम साधनं योगक्षेम साधनं च तैः प्रतिपाद्यते विशिष्य यत्र यत्र वेदांत वाक्यानि वर्तन्ते तादृश ग्रन्थेषु तेषां व्याख्यानं भारते वर्तमान
भगवद्गीतायाः व्याख्यानं तत्रैव पुनः सनत्सुजातीय ग्रन्थस्य व्याख्यानं तैः कृतम्। एवं धर्मसूत्रेषु चतस्रः खण्डिकाः वर्तन्ते। तेष्वपि ब्रह्मप्रतिपादनाय ब्रह्मस्वरूपप्रतिपादनाय व्याख्यानं भाष्यं कृतम्। एवं क्रमेण यत्र यत्र वेदान्तभागः उपनिषद्भागः प्रतिपादितः तत्र तत्र तैः तादृशं भाष्यं निर्मितं वर्तते। अपि च कियान् समयः वर्तते? अयि भोः, Acharya, another 10 minutes. 10 minutes, okay. एवं क्रमेण परिशील्यमाने सर्वेषाम् अर्थात् अज्ञानिनां सगुणभक्तानां कर्मकाण्ड प्रतिपादित कर्मानुष्ठातॄणाम् अनन्तरं वेदांत विषये वर्तमानानाम् अर्थात् धर्म अर्थ काम मोक्षेषु चतुर्ष्वपि तेषां प्रतिपादनं कृतम्। एतेव पुरुषार्थाः पुरुषैः अर्च्यन्ते। वस्तुतः अत्रापि कश्चन विचारः अवान्तरविचारः वर्तते। तत्तु पूर्वपक्षरूपेण स्वीकर्तव्यम्। वस्तुतः पुरुषार्थः कामः एक एव। मोक्षः स्यादिति वा आहोस्विदु धनं स्यादिति वा पुत्राणि भवेयुः इति वा इत्यादि। अन्ये सर्वे धर्मः तत्साधनं क्लेशरूपः। यतोहि ज्योतिषोमेन यजेत स्वर्गकामः इत्यादि वचनेषु यागः क्लेशरूपः। पंचसु वा दशसु वा तत्र दिवसेषु यागदिवसेषु उपवासः कार्यः, स्नानमपि न कार्यम्। एतादृश क्लेशरूपस्य अर्थ्यत्वम् अर्थात् कामनाविषयत्वं कामविषयत्वं यत्र कुत्रापि भवति वा? क्लेशो मम स्यादिति यः कोऽपि मनुते वा मनसि चिन्तयति वा? तत्र वर्तन्ते वदन्ति सुखं मे भूयात् दुःखं मे मा भूत् इति सर्वप्राणि साधारणोऽयं कामः विवेचनवतां मनुष्याणामेव न पशूनामपि। यथा बालतरुणादिकं वत्साय गोवत्साय दीयते सः आगच्छति, दण्डं प्रदर्शयामः गच्छति। एतत् समानं सर्वप्राणिनां सर्वप्राणि साधारणोऽयं कामः। अतः क्लेशः न केनाप्यपेक्षते। धर्मः इति चेत् एकादश्याम् उपवासः कर्तव्यः, द्वादशी दिवसे द्वादशी पर्यन्ते काले एव यावत् पर्यन्तं द्वादशी वर्तते तस्मिन् समये भोजनं कर्तव्यं, प्रातः वा मध्याह्ने वा। एतादृश उपवासादि क्लेशः केन अपेक्षते धर्मः इति चेत्? यज्ञः इति चेत् मया उक्तं न, तेषु दिवसेषु उपवासः कर्तव्यः। यदि मन्येतोपदिश्यामीति वदनं धानासक्तु व्रतमित्यनुव्रतयेत्। यदि 40 दिवसेषु उपवासः कर्तव्यः इति चेत् यज्ञे कर्म अनुष्ठानमपि कर्तव्यं किल, सिद्धिः कथमायाति? अथवा उपदस्यामि नश्येयम् इति भावना स्यात् तदा ओदनं वा दानाः वा सत्तून् वा घृतं वा किमपि अनुव्रतरूपेण स्वीकर्तव्यम्। इत्येवं क्रमेण वर्तमान क्लेशः केन अपेक्षते धर्मः इति चेत् एतेन उपवासेन महत्फलं धनादिकं पुत्रादिकं वा भविष्यति इति कृत्वा तदर्थं धर्मः अनुष्ठीयते। यथा धनसम्पादनाय प्रतिदिनम् इदानीं वृत्तिं कुर्वन्तः उद्योगरूपेण तत्समये तत्र गमनं तत्र कर्म यावद् वर्तते तावत् शिरोवेदना सत्त्वेपि तदनुष्ठानम् इत्येवं क्रियते। अन्यथा धनं नायाति। ड्यूटी इति वदन्ति किल, तत् कर्तव्यमेव इति कृत्वा धर्मः अनुष्ठीयते। अतः धर्मं न कोऽपि अपेक्षते, परन्तु धर्ममार्गेण समापन्नं यद् वर्तते तत् सुखम् अनुभवाय कल्पते। केवलं लौकिकरूपेण अन्येषु मार्गेषु यत् सम्पाद्यते तादृशं भोगाय न कल्पते। पुत्रकामेष्टिः क्रियते चेत् रामसदृशः पुत्रः उत्पद्यते, तथा न इति चेत्
अन्ये अन्ये धर्मविरुद्धतया यदि पुत्रोत्पत्तिः क्रियते अर्थात् विरुद्धकालेषु विरुद्धदेशेषु इत्यादिरूपेण तत्र महान्तः दुर्मार्गवर्तिनः ते जायन्ते इति लोकेपि अनुभूयते एव। अतः कामार्थं धर्मः अर्थोपि अर्थः धनमिति चिन्तयन्तु। यद् धने सत्त्वेपि तत्र गोक्षीरं वा महिषीक्षीरं वा काफीपानार्थम् अपेक्षते चेत् आयाति वा धनमात्रसत्त्वे तदर्थं पुनः गौः महिषी वा पालनीया तस्मात् क्षीरं नेतव्यमेव इति क्रमेण धर्ममार्गेण सम्पादितं सर्वम् अस्माभिः अनुभवयोग्यं भवति इत्येतदर्थं धर्मः अपेक्षते। अनन्तरम् अर्थः धनं वर्तते चेत् सर्वं सम्पादयामः इति धिया अर्थः अपेक्षते। वस्तुतः न तौ कामौ कामः इति चेत् पुरुषार्थः मोक्षः इति चेत् सोऽपि वस्तुतः पुरुषार्थो भवितुं नार्हति। यतः मोक्षे वर्तमानः पुरुषः इति रूपेण वर्तते। इदं फलम् अनुभवामि इत्याकारकज्ञानरूपेण तत्र अनुभवति वा आनन्दरूपेण अवतिष्ठते। अत एव उच्यते ब्राह्मणस्य तु देहोऽयं न तु भोगाय कल्पते। इह अमुत्र च इहलोके इह तपसे क्लेशाय महत् तपः कर्तव्यम् अनेन तादृश तपसा मोक्षः लभ्यते। मोक्षः इति चेत् आनन्दस्वरूपेण अवस्थिते वा इदं फलं मया अनुभूयते इत्याकारक त्रिपुटिज्ञानं नास्ति तत्र। एतादृशसिद्धान्तः वेदे वर्तत इति वेदे वा वेदः इति चेत् उपनिषदामपि वेदत्वमेव मन्त्रब्राह्मणयोः वेदनामधेयम् इति आपस्तम्भः प्रतिपादयति। ब्राह्मणस्य ब्राह्मणभागस्य वेदत्वं नास्ति इति कैश्चित् मूर्खैः उच्यते। यदि ब्राह्मणभागो नास्ति उपनिषदां व्याख्यानमपि वा मूल मन्त्रभागस्य व्याख्यानं वा कर्तुं न शक्यते, अनुष्ठानं कर्तुं न शक्यते। अतः तादृशविज्ञान लौकिक ऐहिक आमुष्मिक ऐहिकमिति चेत् जीवनाय उपयोक्ष्यमाणम् आमुष्मिक इति चेत् तत्र पुनः स्वर्गादिभोगः एकः मोक्षः एकः तत्र परमपुरुषार्थः मोक्ष एव इति प्रतिपादयन्तः सर्वेषां पुरुषाणां क्षेमाय योगाय च योगक्षेमशब्दो क्षेमशब्दः मुक्तिपरः इति व्याख्यान्ति शङ्करभगवत्पादाः धर्मसूत्रभाष्ये। क्षेमः इति चेत् स्थितस्य परिरक्षणं। कीदृशं स्थितस्य? चैतन्ये परब्रह्मणि वर्तमानः अयं जीवः अहं चैतन्यस्वरूप एव इत्याकारकज्ञानं यद् वर्तते तदेव स एव मोक्षः इति महता श्रमेण तेषां वचनान्येव ज्ञातव्यानि इति चेत् महान् परिश्रमः संवत्सरेषु क्रियते एकैकस्य ग्रन्थस्य। तादृशक्लेशं विना स्तोत्रेषु अतिसुलभतया तैः प्रतिपादितं वर्तते इति कृत्वा सर्वेषां जनानां सर्वाधिकारिणां धर्मे अधिकारी वा अर्थे अधिकारी वा ज्ञाने अधिकारी वा मोक्षे अधिकारी वा सर्वेषां कृते स्वीयं वाङ्मयं लोकाय उपदिश्य तैः महान् उपकारः कृतः। इतरेषु mateषु वर्तमानान् दोषान् सम्यक्तया विविच्य खण्डयित्वा अयमेव मार्गः वेदप्रतिपादितः इति सिद्धान्तं चक्रुः श्रीमद्भगवत्पादाः शङ्कराचार्याः। तेषां जयन्ती माध्यमिकेन अद्य श्रीमतां जगद्गुरूणां शङ्करभगवत्पादानां स्मृतिः अस्माभिरपि कारिता भवद्भिः भवत् संघ माध्यमिकेन इति कृत्वा अहमपि धन्यवादान् प्रतिपाद्य नमस्करोमि। स्वस्ति सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। नमस्कार। Thank you, Acharya, for such an insightful and meaningful address. We are all truly blessed to have got this opportunity to listen to you. Thank you very much for this.
now I request my colleague Dr. Jayaraman Mahadevanji, who serves as the Director of Textual Research for Yoga at Indica, to give a brief English summary of Acharya Chiravuri Sriram Sharma Garu's inaugural address for the benefit of the non-Sanskrit audience. Jayaramanji, please go ahead. You are muted. Sorry. Please unmute yourself. Yeah. Can you hear me now? Yes, yes. Namaste, Nitinji. I'm really blessed to be part of this program on Shankara Jayanti, and also really been blessed to listen to the very erudite presentation of Acharya Sharmaji to the Yatha Jnanata, depending Yatha Shakti. So based on my understanding of the very erudite presentation, I will just present the essence of the talk of Acharya Ji now. So Acharya Ji now commenced his talk by clarifying what is in the context of Shankara Jayanti, what is the meaning of the word Jayanti. So birthday of those great departed souls. So that is generally in our tradition called as Jayanti. Then he said that it is, we can call it, rather than in the context of Shankara Jayanti, we can call it as Shankara Avatarotsavaha. So that is that would be the right explanation to the word Jayanti in the context of Shankara Jayanti. And then Acharya said that 32 years of his Avatara Leela, Shankaracharya had made great achievements. And then even in Shankara Digvijaya itself, it has been clarified that Sakshat Bhagavan Shiva had incarnated as just like Bhagavan Vishnu incarnated as Sri Rama. Similarly, in the form of Shankaracharya, Lord Shiva himself took the avatara. And then the third important point that Acharya clarified is, in our tradition, especially now, what is the date of birth, or when was Acharya Shankara born? All these discussions are conducted, or it happens a lot everywhere. But in our tradition, more than the date, it is his views which are very important. So let us focus on the views and try to imbibe them. So that was the another important aspect that Acharya said. And then Shankaracharya, he clarified while explaining the views of Shankaracharya, or the contribution or the important teachings of Acharya Shankara. Sriram Sharmaji clarified that Shankaracharya was the real Jagadguru because of his compassion of catering to all components of the creation. Everyone was taken care of. That was the essence he carried through in the entire talk. We see that each and every category of beings. So for everyone, especially human beings, the literature, the knowledge that was given by Acharya Shankara. So in essence, he was the real Jagadguru. So especially he listed out the various important teachings of Acharya Shankara, various important contributions of Acharya Shankara, where he said that it is Acharya Shankara that who established the Upanishads only, the knowledge and the study of Upanishads only leads to moksha, and then by dharma only artha and kama are to be achieved, and not by adharma, or not by the rightful way of living, by dharmic way of living only wealth and desires are to be achieved, not the other way. And then the third important aspect of Acharya Shankara's teaching, which is universal, so which makes him Jagadguru, which makes him worship as Jagadguru. The third aspect is by practicing, by adhering to dharma, chitta shuddhi is achieved. The mind becomes pure, and it is such pure minds which can reach knowledge, and through that moksha. And then when coming to moksha, the fourth important contribution, so it was this point which was elaborated in great detail by Sriram Sharmaji, where he spoke a lot about, focused a lot about the moksha swarupa that was established, the Brahma swarupa, the Paramatma swarupa that was discussed by Acharya Shankara, where he clarified that in other systems of philosophy, whereas there are 4 types of mokshas are discussed
generally in our tradition, Salokya, Samipya, Sarupya, and Sayujya. Salokya is where the devotee reaches the same abode or the same loka where the divinity is, and then Samipya is proximity to the divinity, and then Sarupya is attainment of a similar form of the divinity, just like the various Vishnu Loka Nivasis look alike. The same Chaturbhuja of Vishnu is seen in other Vishnu Loka Vasis also. So that is Sarupya. But Sayujya, the aspect of Sayujya was established, clarified, and established beyond doubt by Acharya Shankara, where he says Sayujya is Tallinata, becoming one with the Paramatman. For that, he gave the example of how the pot which is immersed in the water. So when that with a hole, when it is immersed in the water, and then so it has water within and water without. When that limitation of the pot is broken, so it is water everywhere. So it is not that one substance is mixed with the other substance. That is not the Tallinata or Sayujya. Rather, it is to be understood as it is water everywhere, means just like the water within and without of a ghata or a pot. Similarly, it is Paramatman all along. Only the limiting factors, the paridhi, has to fall off. So this is the real state of moksha, which is Sayujya, to be attained. And this was very clearly, firmly established by Acharya Shankara. Along with that, the Paramatma Swarupa, various aspects of the Paramatma Swarupa was also clarified by Acharya Shankara in his various commentaries to Brahma Sutra, the Upanishads, the Bhagavad Gita. The aspects that were very much clarified by Acharya Shankara include the Sarvavyapitva, means the all-pervasive nature of Brahman, the Chetanatmakatva, the conscious nature of the Brahman, and then the Nityatva, the eternal nature of Brahman, and then the Jnana Swarupatva of Brahman. That is, Brahman is Jnanam itself. So it is not that Jnanam is an attribute of Brahman. Knowledge is not an attribute of Brahman. Brahman itself is Jnana Swarupa. All the Vedanta Vakyas were discussed or kind of clarified to establish this nature of the Parabrahman. And he also made a very important clarification, gave a very important clarification in his text while quoting this shloka, this mantra, Sarve Veda Yat Padam Amananti. He quoted this. All the Vedas speak only about the Brahman. So it is not only in the Vedanta Vakyas, the Upanishad Bhaga alone, in the Upanishadic portion alone, he did not clarify that Brahman is the ultimate reality with which one should become one. No, from every portion of the Veda. So be it the Purvakanda or the Uttarakanda, everywhere it is the self-same Brahman, the Paramatman, Satyajnana Anantarupa. So it is that Brahman which has been established, discussed. This he established that even in the Purvakanda, even in the Mimamsa Bhaga, even in the Karmakanda Bhaga, we see a lot of references which indicate that it is the self-same Brahman which is all-pervasive, so which was established. And then in Purvamimamsa also we see in Ima Vishwa Sarva Vishwani Bhuvanani Juhoti. So there is a mantra he quoted from the Purvamimamsa Bhaga, which can be corroborated with the Yatova Imani Ima Vishwa Bhuvana Juhvadrishirhota Nishasada Pitanaha. This was the mantra he quoted. So in that mantra he correlated this Yatova Imani Bhutani Jayante Yena Jatani Jivanti Yat Prayanti Abhisam Vishanti. So that mantra from the Samhita Bhaga has consonance with the Upanishad mantra, which indicates that it is from the Brahman, from everything emerged, and it is in Brahman that everything is established, and it is into the Brahman everything gets merged into. So the same consonance or of ideas in Purvamimamsa and Uttaramimamsa was established by this one example. And in the second example of Purvottaramimamsa Aikya, or the oneness of Purva, the single voice of Purvottaramimamsa in establishing that there is one Brahman, the Advaita Tattva. So that was another example from the Vajapaya Yaga, Shyama Eka Rupa Bhavanti. So this mantra was quoted.
So where it was the Srishti Tattva. So though this mantra in the Vajpaya context speaks about the Pashus. So all the Pashus are in the black color, Shyama Varna. So this was interpreted even by Vidyaranya Acharya, as was mentioned by our erudite speaker. He quotes Vidyaranya Acharya and he referred to Vidyaranya Acharya in interpreting this mantra to indicate that Tama Asit Tamasa Gudhamagre Apraketam. So before Srishti, there was the Tamas only, and then after Srishti, everything emerged. After that, that Tamas was overcome, and then the Srishti manifested. So, and it was only Parabrahman which existed, and then the same Tamas, the non-existence of all the beings. So that was the self-same for every living entity. And so when they manifest, so they are the offsprings of the same Shyama, the Tamas being the source. So in that sense, all the beings which were created are Eka Rupa only, having the Tamas as the source. Means being everything was in the Brahman being established, denoted by the terminology Tamas. But later when they manifest also, though they look different, they are all Shyama only. They emerge from the self same in the unmanifest state. They may be in the form of Tamas, but when they manifest also, because it is the same source, they are of the same form, Eka Rupa only. So this tattva, that all of the beings have the same source, which is acceptable to the Vedanta, can be connected with this Shyama Eka Rupa Bhavanti from her Samhita portion also. So this he quoted as the second example to show the consonance of Purvottara Mimamsa in the context of establishing that there is only one source, there is Advaita Tattva, that is Parabrahman Sachidananda Swarupa. And he also established or discussed the fact how Acharya Shankara established that Brahman is Avang Manasa Gochara, and then the Neti Neti, the various Vakyas which established the Neti Neti, not this, but the Satyajnana Ananta Rupa of Brahman. So that is another aspect of Shankaracharya's discussion in the various Shastras which he firmly established. And even this dharma, these qualities of Satya, Jnana, Ananta are not attributes that belong to Brahman. It is not Satyatva Vishishtam Brahma. It is not that the Brahman is endowed with the quality of Satyatva. Satya itself is Brahman, Jnanam is Brahman, and that Anantatva is also Ananta, Brahman is also Ananta. So they are not to be seen as an attribute to the Brahman. They are Swarupa itself. So all these are clarified in the various texts that he commented upon on Vedanta, and especially he focused more on Acharya Sri Ram Sharma ji focused on the Brahma Sutra Bhashya, where he discussed that Sarvesham Vedantanam Parabrahmani Tatparyam. So all the Vedantic sentences lead us to the same Parabrahman. So this is the quotation from Shankara Bhashya he gave to establish how Acharya in the commentary to Brahma Sutra toiled hard, means he presented or he used all the faculties to establish that all the Vedantas, the Tatparya of all the Vedantas are established in the Parabrahman only. Then he discussed about the Atha Shabdartha, where everyone, the Adhikara of everyone is indicated. And then Acharya Sharmaji also mentioned about the Adhyasa, Atasmin Tadbuddhihi, wrong perception, the misconception that this is I. So this Mamakara and Ahankara, so wherever it should have been mine, so we consider it as I. So a wrong superimposition of that which I am not. So I superimpose myself there. So hence he analyzed all these in the Panchakoshas, be it Annamaya, Pranamaya, Manomaya, Vijnanamaya, with all suitable examples and descriptions. He said that in all these koshas, we have this Ahantva Buddhi, this is I, but rather all these are not the real nature. It is the Anandamaya Kosha, which is the Jnana Swarupa, which is the ultimate reality.
that has to be realized. So this idea, so if Acharya Sri Ram Sharma ji mentioned that if one understands this discussion on Adhyasa in Brahma Sutra Bhashya, then the entire discussion in all Vedantic commentaries of Acharya could be understood easily. So this is a very central idea that he mentioned, that Adhyasa has to be understood. So that is one very important portion of Brahma Sutra Bhashya that everyone should focus on. So, and especially he also mentioned that for such a kind of jnana, the adhikara sampanna. So one should equip oneself with the adhikaras of mumukshutva, desire to get liberated, nitya vastu viveka, the discrimination between what is eternal, what is not eternal, vairagya, dispassion, and also samadhi shatka sampatti, etc. All those, one should prepare oneself with all these adhikaras and these qualifications, and one can, if one approaches this Vedantic Brahma Sutra commentary with this preparation, then the knowledge one can receive from the Vedantic lore. And then another important aspect that Acharya Sri Ram Sharma ji said is that the clarity that arises from the literature of Shankaracharya, where he says that Shiva Vishnu Abheda, there is no difference between Shiva and Vishnu. And he also quoted from various sources, various commentaries, by stating that whoever sees the difference between Shiva and Vishnu, the difference, those who see the difference between Shiva and Vishnu, their lifespan will be reduced. So Shiva Vishnoho Veda Darshitvam Ayushaha Ayushi. So those who do not see the difference between Shiva and Vishnu, Ayushi Swasti Bhavati, their lifespan will be firm. So they will be good, they will live long. So which by implication means those who have that Veda Drishti, so they have their lifespan will be affected. So hence, so this idea is also a very important idea that Acharya Shankara has discussed, and the notion that even in the Vyasa Rachita Puranas, people tend to see Sattvika, Rajasika, Tamasika Veda, nothing at all. So going by this Shiva Vishnu Abheda, it is not right, it's not proper to see the differences in the Vyasa Rachita Purana as Sattvika, Rajasika, Tamasika. All these lead us to the same Paramatman. That is the drishti that Acharya Shankara has given. So this was highlighted by Sri Ram Sharma ji, and further. So this much for moksharthis, those who desire to attain liberation. For moksharthi bhinna, those who are not those who are not really attuned towards the goal of moksha. So the entire Stotra Sahitya has been written. So while saying that, he also clarified that even those who do not consider moksha as their goal are still moving towards the grand goal of moksha only. And for them, all the Stotra Sahityas are given, all the Stotra literature was given, where to attain various desires of this life, one can worship various Saguna Devatas, various divinities like Shiva, Vishnu, and so many other divinities are there. So stotras and all those divinities are given to attain the various desires of life. To this, he gave a beautiful example that when one undertakes a long journey, so we take a break. So, and in that break, we have to cook, we have to take bath, etc. For that, we need so many material. But our destination is moksha. But in that path, we take a break in various places. So all these intervening lives before moksha is like the breaks that we take from the higher, longer, ultimate grand destination. So for that also we need material, we need all supplies to sustain us towards the ultimate goal. So for that, all these Saguna Devata Upasana in the form of stotras like Bhajagovinda, etc. are needed. So this is a beautiful perspective Acharya Sri Ram Sharma ji has given. And that Sahitya also that Acharya gave in the form of stotra is sublime. So he said, for example, he quoted the Kanakadhara Stava. Even when Acharya Shankara was a very small child, it is not in his Yati Jivana, not as a life, as a monastic, he wrote that. Even when he was a child, he wrote the Kanakadhara Stotra,
which now forms part of Mantra Shastra. So such is the greatness of Kanakadhara. For example, in the Kamalalaya mantra, the details was given by Sri Ram Sharmaji, where he says in the Kamalalaya mantra Upasana, there is a portion of Shri Sukta, then there is a portion of Kanakadhara Stotra, and then the Kamalalaya mantra. So when these three portions they are combined together, and then those upasakas of Kamalalaya mantra, they do the upasana in this way. So in such is the stotra utterances also of Acharya, which has reached the, or which are now worshipped or used by the various mantropasakas also. So all the stotras are also, with all the anganyasa, karanyasa, are used as mantra. This was a very important idea that Acharya gave. And then another, so this is to attain various kinds of desires, even to overcome various diseases, illness, or the pain that the suffering that the diseases inflict upon us. Stotras like Naham Deho Nendriyan Yantarangaha. So he quoted a personal experience from his life. Acharya Sri Ram Sharmaji quoted that I am not this body, I am not the senses, I am not the mind, etc. This is the stotra given by Acharya Shankara. So when he as a child or in his younger days, he chanted this shloka, then he had a scorpion bite, which was an extremely painful experience. That pain experience was not there, as he could internalize this meaning by chanting that stotra. So that pain from that sting of the scorpion, he could not feel. So all the, be it attainment of various desires, or be it overcoming sufferings inflicted upon us by various vyadhis, adhis, etc., the stotra sahitya of Shankara Acharya helps the moksharthi bhinnas also. And also, he also gave so many intricate details that he understood from Shankara Sahitya. For example, in the Chatushashti Upachara, from that mantra, he says, normally while offering the mantra pushpa, we see people offering the mantra pushpa at the feet of the Lord, whereas in that Chatushashti Upachara literature of Acharya Shankara, there is references which clarifies that the mantras chanted with mantra pushpa, with flowers in hand, has to be offered on the head of the divinity, which is worshipped. So such a clarification, be it Dharma Shastra Rahasya, be it Karma Rahasya, and be it the Mantra Shastra, all this is found in the Shankara Stotra Sahitya itself. And a remarkable insight that Acharya Sri Ram Sharmaji gave is, if Kalidasa had not taken birth before Acharya Shankara, he would not have become famous, because that Stotra Sahitya is also very rich in poetic elements, be it Alankara, be it all the various kind of Shlesha, Utpreksha Alankara, etc. Acharya Shankara in his Stotra Sahitya excels. And so he gave an example from the Kanaka Durga Ananda Lahari, where he points it out as a pinnacle or epitome of an example for Utpreksha Alankara and Shlesha Alankara, when he quoted that Chukoyam Vijnani. So I am not elaborating upon that. One can refer to that Kanaka Durga Ananda Lahari to enjoy it more. One can explore more and understand. I am leaving it at that. And so be it Dharma Shastra Rahasya, Karma Rahasya, or Kavya Saundarya, and also the Dharmartha Prapti. So the Stotra Sahitya caters to every being, and there are simpler shlokas also to reach much more deserving adhikaris, this Bhajagovinda, etc. So all this literature of Stotra Sahitya, be it Vishnu Sahasranama, all the Gita, Vishnu Sahasranama, all this have been glorified by Acharya Shankara in Bhajagovindam. And he also gave an important insight on, so the Stotra Sahitya, when we read, we see that Bhakti is the central theme. And what is the Rahasya of Bhakti? What is Bhakti Rahasya? He says that Acharya Shankara in all his Stotra Sahitya clarifies that Jivatma Aikya Anusanthanam. So that is how Bhakti has to be understood. It is not that there is the divinity is different, I am different. So that is not the way. The theme of every Bhakti approach is towards the realization that the Jivatma and Paramatma are one and the same. So though
he wrote a lot of Stotra Sahitya, but this Vedanta Siddhanta of the final philosophy or the principle of the Vedanta, that the Paramatman and Jivatman are one and the same, that he never compromised, even in the Stotra Sahitya. So, hence, this is a very important insight while looking into the Stotra Sahitya of Acharya Shankara also. And towards the conclusion, Acharya Ji said that the Acharya Shankara picked and chose such texts which were rich in Vedantic insight, and took efforts to clarify or bring forth the Vedantic details in them to understand the Vedanta Siddhanta proper, be it Bhagavad Gita, be it Sanat Sujatiya. Even there is a commentary on the Dharma Sutras, where Acharya Shankara saw the Paramatma Tattva being explained. So, for attaining, in the process of, be it Dharma, Artha, Kama, Moksha, while explaining all the Purusharthas also, in all the various bhashyas of Shankara, Acharya Shankara has always never compromised on this Vedanta Siddhanta of Jivatma Paramatma Ikyam, and gradually leads all the sadhakas towards the final destination of the Sayujya Rupa Moksha. So that was mentioned, and that's why he also clarified, even when we use the word yoga and kshema, in normal conversational parlance, the word kshema has been interpreted as Stitasya Pariraksh or Stitehe Parirakshanam, which is Swarupa Avasthanam, being established in the true pure conscious nature. So in this way, so no stones were left unturned by Acharya Shankara, though reaching out to every category of people or all kinds of adhikaris, he reached out, but without, he carried the message of the same Advaita Siddhanta. And this is the literature for all. He created such kind of literature. So though we could not serve him in person, so this was an opportunity to verbally pay a homage to Acharya Shankara, and he thanked the organizers for the opportunity. Thank you, Jayaramanji, for the wonderful and concise summary of the inaugural address. Thank you very much. I'm sure all our audience from across the world have hugely benefited from the inaugural address by the Sharma Garu, as well as the English summary by Jayaramanji. I'm hopeful that more and more people will participate and make this year's festival a grand success. And please follow us on Facebook, Twitter, and Instagram for updates about the lectures and the sessions that panel discussions and interviews that we have scheduled for this festival. And with this, we conclude this session. Hope to see you all. Today evening, we have a session by Professor Penna Madhusudanji, and it is a very interesting talk. It's about non-duality outside Shankara Sampradaya, with a special reference to Gyaneshwari. So please join. If you have not registered, please do register. You have to register separately for morning and evening sessions. So with this, we conclude this session. Shri Guru Namaha.